Next session is by Shri T.N. Prabhakar ji, Retired Director, Department of Higher Education, Government of Karnataka. Editor, Bharata Darshana, Kannada Mahabharata in 32 volumes, Kannada Ramayana in 11 volumes, Kannada Bhagavata in 9 volumes. He has been honored with many awards. Now I request Shri T.N. Prabhakar ji to come to the dais and present the paper. ॐ रजसामान्ययोगुंषि साहि श्रीरमृता सताम् संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवा भागं यथा पूर्वे संजानाना उपासते समानो मंत्रः समितिः समानी समानं मनश्चित्तमेषां समानमस्तु वो मनो यथा आवस्सु सहासति। ॐ शान्ति शान्ति शान्तिः। ओंकारप्रौढमूलः क्रमपदसहितः छन्दविस्तीर्णशाखः ऋक्पत्रः सामपुष्पः यजुरधिकफलः अथर्वपुष्पं दधानः यज्ञच्छाया समेतः द्विजमधुपगणैः सेव्यमानः प्रातः मध्ये सायं त्रिकालं सुचरितचरितः पातु नो वेदवृक्षः। आगतान् सर्वान् जिज्ञासु बन्धून् प्रणमामि। अद्य बहु सन्तोषस्य धन्यतायाश्च दिनमस्ति यत् हेमन्तऋतौ मार्गशीर्षमासे मार्गानां शीर्षरूपं शिरसि स्थितं यत् विचारणार्थं तथा च विशेषचिन्तनार्थं योग्यमासः अस्ति, तादृशे मासे सुवर्ण इति नामधेयाङ्कित आश्रमे वेदानां विषये चिन्तनं प्रवर्तते इति। केवलं कदाचित् ईदृशचिन्तनं न भवेत्, प्रतिनित्यकर्म इदं भवेत्। नित्यं कर्म कथमित्युक्ते वेदानां विषये चिन्तनं स्यात्, अन्यथा तत् केवलम् उदरपोषणार्थं स्यात् इति चिन्तयन्ति। एका पूर्वतना घटना मया स्मर्यते। 1788 इति मन्ये तदा प्रथम सुप्रीं कोर्ट् सर्वोच्चन्यायालयः भारते स्थापितः कोल्कत्ता नगरे। यतोहि तदा ब्रिटिश् साम्राज्यशीलता तत्र आसीत्। तदर्थं प्रथममुख्यन्यायाधीशः इंग्लैंड देशात् आनीतः, तस्य नाम सर् विलियम् जोन्स् इति। पूर्वं तेन 21 भाषाः अधीता, 21 लैंग्वेजेस् ही मास्टर्ड। यदा भारतम् आगन्तुं तस्य आज्ञापत्रं भवति तदा सः बहु रोमाञ्चितः। किमर्थं? भारतं गमिष्यामि, ज्ञानस्य केन्द्रं गमिष्यामि, संस्कृतस्य मूलभूत सरित्या अस्ति महानदी, तत्र अहं प्रविशामि। सुप्रीं कोर्ट चीफ जस्टिस् भवामि इति गौणः विषयः। प्रधानविषयः भारतस्य ज्ञानगङ्गायां परिपूतः स्नामि, आनन्दमनुभवामि इति। आगतः, स्वस्य कार्यालयः स्थापितः, सर्वव्यवस्थाः अभवन्। सप्ताहानन्तरं तस्य आप्तकार्यदर्शी पृष्टः, महोदय अत्र संस्कृतं पाठयितुं कः आचार्यः अस्ति इति। तेन कार्यदर्शिना विमृश्य
कृष्णानगर इति अग्रहारः अस्ति 20 किलोमीटर् 20 किलोमीटर्स् अवे फ्रम् कोल्कत्ता तत्र पाठयितुं समर्थाः सन्ति एषः कार्यानेन गच्छति प्रतिनित्यं प्रभाते 6:00 दूरे एव कार्यानं संस्थाप्य सामान्यजनवत् सामान्यपुरुषवत् वेषं धृत्वा तत्र गत्वा पादयोः प्रणम्य एतस्य कृते तेषां गृहस्य अन्तः प्रवेशः नासीत् यतोहि गोमांसखादितारः एते ये गोमांसं खादन्ति तेषां नामापि न स्मरणीयं तेषां कृते कुत्रापि प्रवेशः न स्यात् तथापि सः संस्कृते आसक्तः खलु कश्चित् संस्कारः अस्ति पूर्वजन्मनाम् अतः तत्र यत्र प्राङ्गण अङ्गनं भवति जगुली इत्युच्यते कन्नडभाषायां तत्र आरम्भे एव सर्वे सामाजिकाः आगत्य उपवेष्टुमर्हन्ति रात्रौ स्वपितुमर्हन्ति तथा रीत्या धर्मस्य स्थानं तत् निःशुल्कं तत्र उपावेश्य तं संस्कृतं पाठयन्ति सः बहुधा स्फूर्तिप्रदः अभवत् अनन्तरं सः प्रथमम् अभिज्ञानशाकुन्तलस्य इंग्लिश् रूपान्तरं लिखति 1789 तदर्थं रायल् एशियाटिक् सोसैटी आफ् बेङ्गाल् इति संस्थां च सः स्थापयामास इंग्लिश् अनुवादग्रन्थः इंग्लेण्ड् अमेरिका जर्मन् इत्यादि देशेषु अत्यन्तं प्रसिद्धः अभवत् तेषां विचारः आसीत् भारतीयाः केवलम् अन्धविश्वासजनाः ते स्वकीय लघु लघु शिशून् जगन्नाथस्य रथयात्रा भवति किल तत्र चक्रयोर्मध्ये स्थापयित्वा मारयन्ति नद्यां लघु शिशून् क्षिपन्ति ईदृशी अपप्रथा आसीत् भारतीयानां विषये यदा शाकुन्तलनाटकं तैरवलोकितं दृष्टं विमृष्टं चर्चितं पाठितं तदा तेषां भावः एव भिन्नः अभवत् तदारभ्य ते सर्वे भारतमागन्तुं प्रवृत्ताः संस्कृतं ज्ञातुं प्रवृत्ताः वेदान् अभ्यसितुं प्रवृत्ताः एवम् अयम् इतिहासः 225 इयर्स् बिफोर् तत्र आरब्धः इति अस्माकं सर्वेषामपि सन्तोषस्य विषयः अहं प्रार्थये यद् भवन्तः भवत्यः सर्वेपि सर्वाः अपि गृहं गत्वा इमां घटनां स्वपुत्रपौत्र बन्धुजनानां कृते वक्तव्यः अयं विषयः इयं घटना येन वयं सर्वे भारतीयाः वयं न कदापि वयं नतमस्तकाः भारतीयाः ज्ञानस्य प्रकाशे रताः देशः भारतदेशः वेद इत्युक्ते ज्ञानमित्यर्थः ज्ञानप्रकाशशीलः देशः भारतः तथा च भारतीयः न कदापि नतमस्तकः अन्यस्य पादयोरुपरि भवति परन्तु भगवतः पादसन्निधोः तथा च सज्जनानां पादयोः प्रणिपातः इति भवति इति इयं घटना मया आदौ स्मर्यते तत्र ईशावास्य उपनिषदि एकः विचारः अस्ति विद्याञ्च अविद्याञ्च यस्तद्वेद उभयगुं सः अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते उदरपोषणार्थम् इति यद्यत् पठ्यते यच्चत् संशोधनं क्रियते IT वा भवतु BT वा भवतु तत् सर्वमपि अविद्या इति कथनम् अविद्या किमर्थम् उदरपोषणार्थं सर्वम् उदरपोषणार्थं पंच इन्द्रियाणां कृते आहारं दातुमेव प्रवृत्ताः एताः विद्याः ताः त्याज्याः इति नास्ति ताः अपि सेव्याः परन्तु विद्यावान् यतोहि सः BE ME MS MBBS सः विद्यावान् चेत् नैव सः अक्षराणां ज्ञानं जानाति पंच इन्द्रियाणां कृते यत् सुखं दातव्यमस्ति तद्विषये मग्नः परन्तु मानवस्य जीवनस्य लक्ष्यं तदेव न पंच इन्द्रियाणां तोषः तत्र शुनकाः सन्ति किल तत्र महिषाः सन्ति किल ते सर्वे पंच इन्द्रियाणां तोषं कुर्वन्ति अस्माकम् अपेक्षया बहु उत्तमसन्तोषः तेषु तत्र भवति अतः पंच इन्द्रियाणां तोषः एव न ज्ञानं नराणाम् अधिको विशेषः ज्ञान एव मनुष्यस्य विशेषः ज्ञानेन हीनः पशुभिः समानः भवति
अतः अस्माभिः सम्यक् स्मर्तव्यम् अस्माकं प्राचीनः देशः भारतदेशः ज्ञानदेशः अस्माकं वेदसाहित्यं यदस्ति तद् ज्ञानसाहित्यमस्ति वेदमाश्रित्य रचितं पञ्चमवेद इति ग्रन्थः सर्वेषां कृते उपकारकः भवतु इति महर्षि वेदव्यासेन विरचितः महाभारतग्रन्थः सः अपि ज्ञानप्रधानग्रन्थः अस्ति अतः तादृशग्रन्थाः पठनीयाः तदुच्यते विद्या अविद्यया मृत्युं तरति मृत्यु नाम आदिशङ्कराचार्याः भाष्ये लिखन्ति क्षुत्पिपासा क्षुदस्ति पिपासा अस्ति सत्यं क्षुत् शमनं करणीयं पिपासा शमनं करणीयं तदर्थं यद्यत् पठ्यते यद्यत् सर्टिफिकेट् प्राप्यते तत् सर्वमपि अविद्या तद् भिन्नम् आत्मनि यो यः सन्तोषः अस्ति या रतिरस्ति यद्वै भूमा तद् विशेषं यद् भूमा भवति तद् विशेषः भवति अतः इन्द्रियाणि अतिरिच्य यद् मनः भवति मनसि स्थित ज्ञानं यद् भवति यत् अहं ब्रह्मास्मि इति उपनिषत्सु उच्यते तदर्थम् अस्माकं जीवनस्य लक्ष्यं स्यादिति ईशावास्य उपनिषदः अयम् आशयः अस्ति प्रस्तुतः मम विषयः वेद लिविङ्ग् वेद इति बहु उत्तम क्याप्शन् शीर्षिका दत्ता अस्ति मया चिन्तितम् इदानीं लिविङ्ग् वेद अभवत् LEAVING तादृशदुस्थितिं प्राप्ताः वयं तत्रापि कदाचित् वर्षकाले प्रकाशः भवति किल आकाशे तथा रीत्या एक विद्युत् प्रकाशः अस्ति लिविङ्ग् वेद अस्ति किल यदा कदापि उदासीनता मास्तु यदा कदापि हताशाः मा सन्तु यत्र कुत्रापि एकस्मिन् कोणे स्थितः एकः दीपः ज्वलति ततः सहस्रं दीपान् वयम् उद्दीपयेम एकः दीपस्तु ज्वलत्येव अरविन्द घोषः आसीत् माताजी आसीत् आर्एल् कश्यप आसीत् अन्येपि बहवः यद्यपि बहुसङ्ख्याकाः न सन्ति तथापि अङ्गुलिगण्याः एव स्युः तथापि दीपाः सन्ति दीपतः दीप कार्तिकमासस्य अयम् आदेशः अस्ति अथारीत्या करणीयमिति तादृशे सन्दर्भे कर्णाटकदेशे कर्णाटकभाषायां वेदानां व्याख्यानविषये यो यः महान् प्रयत्नः कृतः आसीत् तद्विषये परिचयः करणीयः इति अयं विषयः अस्ति पश्यन्तु इदं पुस्तकं ऋग्वेदसंहिता मैसूरु महाराजवर्येण जयचामराजेन्द्र वडेयर् महोदयेन आश्रयं दत्त्वा दशाधिकमहान्तः पण्डिताः तत्र उपविश्य रचितवन्तः सायनभाष्यस्य कन्नड अनुवादम् एकं सम्पुटं वा न इदं प्रथमम् एतस्मिन् सम्पुटे केवलम् 18 ऋक् 18 ऋक्कुगळु 18 mantras are commented that's all it is having about 10,520 so that is in 36 volumes of this size nobody can shoulder these volumes no never possible 36 volumes so it is called as ऋग्वेद संहिता पूर्वपीठिका सायनभाष्य संहिता एवम् अन्तः एवं चित्रयुक्ता इदमस्ति एतस्मिन् एवमस्ति विषयः आदौ पीठिका अस्ति एतस्याः योजनायाः पीठिका अस्ति अनन्तरं वेदानां विषये पीठिका अस्ति अनन्तरं वेदभाष्यानां विषये पीठिका अस्ति सर्वाः पीठिकाः मिलित्वा 700 पेजेस् पीठिकाः 700 पेजेस् ऑफ दिस साइज कथमस्ति पीठिका इति इदानीं पश्यन्तु वेदविमर्शन विद्वन् मण्डली अध्यक्षರು जगद्गुरु नागलिंग परिव्राजकाचार्य शिल्पसिद्धांति शिवयोगी सिद्धलिंग स्वामिगळु सदस्यರು श्री HP ವೆಂಕಟರಾವ್ आस्थान विद्वान् लक्ष्मणाचार्य व्याकरण विद्वान् ಮತ್ತು इतर विद्वांसರು विदुषां नामानि सकृद्वयं स्मरामश्चेत् बहु सन्तोषः भवति यतोहि येषां नामस्मरणेन वयम् आत्मानः धन्यान् मन्यामहे इति
ಎಚ್ ಗಂಗಾಧರ ಶಾಸ್ತ್ರಿಗಳು ಜ್ಯೋತಿಷ ವಿದ್ವಾಂಸರು ಮತ್ತು ಕರ್ನಾಟಕ ಭಾಷಾ ಪಂಡಿತರು. ಎನ್ ಶ್ರೀನಿವಾಸ ಶಾಸ್ತ್ರಿಗಳು ಋಗ್ವೇದ ಘನಪಾಠಿಗಳು. ಹಿಟ್ಟುವಳ್ಳಿ ಬಿಳಿಗಿರಿ ರಂಗಾಜೋಯ್ ಶ್ರೌತ ವಿದ್ವಾನ್. ಹಿಟ್ಟುವಳ್ಳಿ ದೇವರ ಭಟ್ಟರು ಮೀಮಾಂಸಾ ದರ್ಶನಶಾಸ್ತ್ರ ನಿಪುಣರು. ಡಾಕ್ಟರ್ ಜಿ ಎನ್ ಚಕ್ರವರ್ತಿ ಸೈಂಟ್ ಫಿಲೋಮಿನಾ ಡಿಗ್ರಿ ಕಾಲೇಜ್ ಪ್ರಾಧ್ಯಾಪಕः ಸನ್ ವಿಶ್ರಾಂತः. ಎಂ ಎಸ್ ವೆಂಕಟರಮಣಾಚಾರ್ಯः ಸಾಹಿತ್ಯ ವಿದ್ವಾನ್. ರಂಗನಾಥः ಸಾಹಿತ್ಯ ವಿದ್ವಾನ್, ಅರಮನೆ ಸರಸ್ವತಿ ಭಂಡಾರದ ಮುಖ್ಯಸ್ಥರು. ಪುತ್ತೂರು ಕೃಷ್ಣಮಾಚಾರ್ಯ ಸಾಹಿತ್ಯ ವಿದ್ವಾನ್, ಗೌರ್ಮೆಂಟ್ ಓರಿಯೆಂಟಲ್ ರಿಸರ್ಚ್ ಇನ್ಸ್ಟಿಟ್ಯೂಟ್ ಡೈರೆಕ್ಟರ್. एतेषां मण्डलिः रचिता. गच्छति काले अन्ये च विद्वांसः तत्र प्रविष्टाः. केचन विद्वांसः दिवङ्गताः अपि स्युः. यतोहि 15 वर्षाणाम् एषा साहित्ययात्रा. 15 इयर्स्. यथा श्रीरामस्य 14 वर्षाणां वनवासः इत्यासीत्, एतत् इतोपि अग्रे गता 1 संवत्सरः. यतोहि पुस्तकस्य निर्माणं नाम गर्भात् यथा शिशुः उदेति, गर्भात् प्रसवः इति वदामः किल, तादृशी स्थितिः भवति. सामान्यपुस्तकस्य यदि एवं स्थितिः स्यात्, वेदानाम् अध्ययन अध्यापनविषये कथं स्यादिति अस्माभिः चिन्तनीयम् इति अयं विषयः. तत्र मैसूरु नगरात् प्रकाशितं वै.आर्. रङ्गराव् इति प्रೊಪ್ರೈಟರ್, ಚಾಮುಂಡೇಶ್ವರಿ ಎಲೆಕ್ಟ್ರಿಸಿಟಿ ಪ್ರೆಸ್, ಕ್ಲಾಕ್ ಟವರ್ ಸ್ಕ್ವೇರ್, ತತ್ನಮೃತ್. ಯದುವಂಶ ಪಯಃ ಪಾರಃ ಸುಧಾರಕಃ ಸತ್ ಸಂಪ್ರದಾಯ ವೈದಿಕ ವಿದ್ಯಾವರ್ಧಕಃ ಮೈಸೂರು ಧರ್ಮಪ್ರಭುಃ ಜಯಚಾಮರಾಜೇಂದ್ರ ಒಡೆಯರ್ तस्य उदार आशये अयम् अभवत् इति चिन्तनीयं. तर्हि किमर्थं वेदानाम् अर्थः इति अत्र विश्लेषणः कृतः. युष्माभिः चिन्तितः स्यात् ह्यः अद्य. यदधीतम् अविज्ञातं निगदेनैव शब्द्यते, अनग्नौ अगिव शुष्कैधः न तज्ज्वलति कर्हिचित्. यथा वा अग्निः न ज्वलति, अग्निः शान्तः, केवलं भस्म अस्ति विभूतिः. तत्र वयम् उत्तम काष्ठानि यदि स्थापयामः, कथं वा स ज्वलति? न ज्वलति. अतः मन्त्राणां कथनम् उच्चारणं प्रथमसोपानं तत् करणीयमेव. मन्त्रोच्चारणः करणीयमेव. यतोहि जिह्वाशुद्धिः भवति, बुद्धिशुद्धिः भवति, पावनपरिसरः भवति श्रेष्ठः. अतः यत् मन्त्र उच्चारणेन अस्माकम् ऊर्जाशक्तिः वर्धते, तद् आद्यतायां करणीयमेव. परन्तु तत्रैव रतिः समाप्तिः इति मा चिन्तयन्तु इति उच्यते. तत्रैव रतिः अहं वेदाध्यायी इति तथा वदामः चेत्, स्थाणुरयं भारहारः केवलं भारं वहति. यथा वा एकः गार्दभः डाङ्की श्रीगन्धं वहति स्वस्कन्धे, परन्तु तस्य स्वरूपं ज्ञानं किमपि न जानाति. तादृशाः वैदिकाः मा भवन्तु इति कारणेन वेदानां कृते भाष्यं सायणाचार्येण 600 वर्षेभ्यः पूर्वं कर्नाटकस्य विजयनगरसाम्राज्ये, तुङ्गभद्रातीरे विद्यमान साम्राज्ये बुक्का इति महाराजस्य आशयानुगुणं रचित भाष्यं. ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेद सर्वेषां वेदानां कृते भाष्यानि रचितानि. तदर्थं शारदापीठं तुङ्गानदीतीरे शृङ्गगिरिक्षेत्रं यदस्ति, शृङ्गगिरेः समीपे विशिष्ट अग्रहारान् विरच्य तत्र बहून् पण्डितान् आनीय तत्र सायणभाष्यस्य परिष्कारः, रचना इत्यादिकम् अभवत् इति एका महती यात्रा, शिक्षायात्रा, एषा वैचारिकयात्रा, वेदयात्रा अभवत् अस्माकं कर्नाटकप्रान्ते इति कर्नाटकजनानां कृते बहु सन्तोषस्य विषयः. यतोहि कर्नाटक नाम किम् इत्युक्ते, विश्ववेदसम्मेलनं प्रवृत्तं प्रयागक्षेत्रे 20 वर्षेभ्यः पूर्वं. यदा अशोक सिंघाल् इति विश्वहिन्दुपरिषदः अन्ताराष्ट्रीयकार्यदर्शी आसीत्, तस्य अयम् आशयः आसीत् विश्ववेदसम्मेलनं करणीयमिति. 600 वेदपाठिनः आगताः आसन्. तदा सर्वेपि कर्णाटीयविदुषां विषये, कार्यकर्तॄणां विषये एवं वदन्ति स्म, कर्णात् कर्णं प्रति येषां कीर्तिः प्रसरति ते कर्णाटाः. यतोहि
कर्नाटकस्य यः विद्वन्मण्डलिः आसीत् तेषां कृते पुस्तकं नापेक्षितं तथैव ते पूर्णं वेदपठनं कुर्वन्ति स्म, वेदघोषं कुर्वन्ति स्म। 6 दिनपर्यन्तमपि पुस्तकं विना तेषां मन्त्रकथनमासीत्। तादृशं ज्ञात्वा ते सर्वे बहु सन्तुष्टाः आसन्। अतः कर्नाटकस्य कीर्तिः इति अयं विषयः एवं चिन्तनीयः इति अयं विषयः अस्ति। तत्र प्रथमसम्पुटं 1947 यदा अस्माकं स्वातन्त्र्यम् इति राजकीयस्वातन्त्र्यं मास्तु भवति किल तदा आश्वयुजमासस्य विजयदशमी दिने मैसूरु दसरा इत्युक्ते विश्वप्रसिद्धदशहरा महोत्सवः इदानीमपि भवति। अतः विजयदशमी दिने एतस्य प्रथमसम्पुटस्य लोकार्पणम् अभवत्। ततः परम् अभिप्रायाः स्वीकृताः पठितॄणां स्वीकृत्य द्वितीयसम्पुटं 1948 संवत्सरानन्तरम् आरब्धं। तदा ते मुन्नुडि इत्यत्र लिखन्ति, ಯಾವ ದೇಶದಲ್ಲೇ ಆಗಲಿ ಭಾಷಾ ಸಾಹಿತ್ಯವು ಉತ್ತಮವಾದ ಮತ್ತು ಪ್ರೌಢ ಶ್ರೇಣಿಗೆ ಸೇರಿದ ಗ್ರಂಥಗಳ ರಚನೆಯು ಆ ದೇಶದ ಜನರ ನಡೆನುಡಿಗಳ ನಾಗರಿಕತೆ ಮೇಲೆ ಮಹತ್ವದ ಪರಿಣಾಮವನ್ನು ಉಂಟು ಮಾಡುವುದರಲ್ಲಿ ಸಂದೇಹವಿಲ್ಲ। यदि अस्माकं प्रान्तः तमिळ्नाडु प्रान्तः, केरळ प्रान्तः अथवा बङ्गप्रान्तः ऊर्ध्वमुखगमनमस्ति तत् प्रान्तस्य इत्युक्ते भारतस्य यद् विशिष्टं साहित्यमस्ति तत्तत् प्रान्तस्य यद्यद् विशिष्टं साहित्यमस्ति तस्य प्रकाशनं भवेत्, जनानां कृते लभेत तत् साहित्यं, ते पठेयुः, स्वजीवनं यथा उत्कृष्टं भवति तथा रीत्या भवेत्। उत्तिष्ठता मा स्वप्ता अग्निमिच्छध्वं भारताः इति वेदानां सन्देशः। अयि जनाः उत्तिष्ठन्तु, मा स्वप्ता शयनं मास्तु, अग्निमिच्छध्वं स्वकीय हृदये विद्यमानचैतन्यरूपी अग्निः यः अस्ति अग्निः तद् अग्नेः आराधनं कुर्वन्तु, सूर्यस्य आराधनं कुर्वन्तु इति तत्र उद्बोधनमस्ति। तदर्थं लोकभाषासु संस्कृते विद्यमानग्रन्थानाम् अवतरणं भवेत् इति अयं विषयः। इदानीमपि पृच्छन्ति, तव भाषायां रामायणमहाभारतभागवतानि सन्ति वा? तव भाषायां सन्ति चेत् तदा सा भाषा पूर्णा इत्यर्थः। केवलम् अहं गच्छामि त्वं गच्छ वाट् आर् यू डूयिङ्ग् इति तेनैव व्यवहारार्थं किञ्चित् कानिचित् वाक्यानि भवन्ति इति चेत् तत् उदरपोषणार्थं भवति। अतः तादृशं चिन्तनीयं। परन्तु किम् अभवत्, ते लिखन्ति बहु सम्यक् विश्लेषणं कृतवन्तः तत्र। यथा वैदेशिकानां महमदीयानाम् आक्रमणम् अभवत्, यदा वैदेशिकानां ब्रिटिश् जनानाम् आक्रमणम् अभवत् तदा अस्मिता इति या आसीत् सा अस्मिता नष्टा। वयं न अभवन्, वयं कथञ्चित् जीवेम उदरपोषणार्थं किमपि शिक्षणं किमपि कायकं कृतिः इत्युक्त्वा तत् जीवनं याप्यते स्म। किम् अस्माकं योगदानमस्ति भारतीयानामिति न ज्ञातमेव आसीत्। तथा रीत्या अन्यदेशीय आचरणानाम् अन्धानुकरणमपि अभवत्। तादृशसन्दर्भानन्तरं यदा दयानन्दसरस्वती, यदा अरविन्द घोष, मदन् मोहन् मालवीय इत्यादयाः महान्तः अत्र जन्म प्रापुः तदानीम् आरभ्य एक नूतन रेनेसान्स् इत्युक्ते पुनरुत्थानम् आरब्धम्। आङ्ग्लभाषा पठ्यतां योग्यम्, आङ्ग्लभाषा काव्यं योग्यं पठ्यतां, परन्तु तत्पूर्वं संस्कृतकाव्यं पठ्यतां, तत्पूर्वं तमिळुकाव्यं पठ्यतां, तत्पूर्वं तेलुगुकाव्यं पठ्यतां। स्वीयमातृभाषा या अस्ति तत्र विद्यमानानां काव्यानां श्रेष्ठ आधारः तव भवेत्, तत्तत्मौल्यानां तत्र जीवने यापनं भवेत्। तदर्थम् अस्माकं चिन्तनमिति नूतन रेनेसान्स् अभवत्। बेनारस् हिन्दू यूनिवर्सिटी वाराणस्याम् आरब्धा 107 107 इयर्स् बिफोर्। तेषाम् आशयः आसीत् सत्येन धर्म ब्रह्मचर्येण सत्यरूपेण तथा च ब्रह्मचर्येण तथा च त्यागेन त्यागदिन्द सम्मानार्हः सुखी भव। सत्यं भवेत्, ब्रह्मचर्यं भवेत्, देशीयत्वं स्यात्, तादृशः एव सम्मानार्हः भवति, स एव सुखी भवति। BHU मध्ये यः पठति तस्य इदं दर्शनं स्यात्।
अन्यत्रापि विश्वविद्यालयेषु ये पठन्ति तेषां कृते एका स्थायी दर्शनम् एवं स्यादिति तस्य आशयः इदानीमपि तत्र वाराणस्याम् इदं घोषवाक्यं प्रकाशितमस्ति तद् अस्माभिः स्मरणीयमिति अयं विषयः। अतः पुनरुत्थानं लघुरूपेण आरब्धम्। इदानीमपि तत् पूर्णविकासतां गता इति नास्ति, परन्तु विकास्यमानः अस्ति। लिविङ्ग् वेदा इति अत्र वेदा जीवति, वेदः जीवति, अस्माकं श्वासोच्छ्वासे जीवति, अस्माकं मस्तिष्के जीवति, अस्माकं गृहस्य जीवनक्रमे जीवति। तथा चेत् लिविङ्ग् वेदा भवति। वयं सर्वेपि देशीयाः भवेम। रामकृष्णपरमहंसः वदति स्म, बहिः गच्छति किल वृत्त्यर्थम् अनिवार्यं, वृत्त्यर्थं यदपेक्षितं तत् क्रियताम्। यदा गृहमागम्यते तदा त्वं भव, तदा त्वं भव। अन्यथा चेत् परकीयः परिस्थः परेषां बुद्धिपूर्वकं किं विकरणीयं तेषाम् आदेशानुगुणं करणीयं क्रियतां वदन् अस्ति। यदा गृहमागच्छति तदा भवान् स्वीयः भवेः इति वदन्ति। तथा रीत्या अस्माभिः चिन्तनीयम्। अदुवರೆಗೂ निद्रावस्थೆಯಲ್ಲಿದ್ದ ನಮ್ಮ ಜನರು ಪಾಶ್ಚಾತ್ಯ तत्समये किं भवतु पाश्चात्यविदुषां विशिष्य जर्मन् देशे वेदानां विषये बहुधा प्रचारः संशोधनम् आरब्धम्। 225 इयर्स् अहम् उक्तवान् किल, तदा रायल् एशियाटिक् सोसैटि आफ् बेङ्गाल् आफ् द शाकुन्तलम् अभवत् इति। तदा ईदृशस्थितिः प्राप्ता। ततः परं महाभारतम् अनुदितं। तदा महाभारतस्य एका घटनां वदामि यत् बहु सन्तोषः भवति इति मन्ये। महाभारतम् 1,00,000 सन्ति। पञ्चमवेदः स्त्रीशूद्रद्विजबन्धूनां त्रयी न श्रुतिगोचरा। अतः अहं निर्ममे महाभारतं यत् सर्वेषां सामान्यानां कृतेपि वेदानां सन्देशः अन्तर्गतः भवेत्, तेषां जीवनं सफलं भवेत् इति। 1,00,000 श्लोकाः इत्युक्ते प्रत्येकस्मिन् श्लोके 4 पादाः, 4,00,000 वाक्यानि, 4,00,000 सेण्टेन्सस्। इंग्लिश् भाषायां तत्र जान् मिल्टन् इति अत्यन्तप्रसिद्धः कविः, अन्धकविः, प्यारडैस् लास्ट् इति काव्यं रचितम्। एकेन छात्रेण समग्र प्यारडैस् लास्ट् कण्ठस्थीकृतम्। तत्र 8,000 किमपि वाक्यानि सन्ति इति। स गत्वा सभायां मिल्टन् सर् पूर्णं कण्ठस्थीकृतवान्। अरे वाच्यतां। सर्वे उपविष्टाः पट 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 इति 3 घण्टापर्यन्तम् उक्तवान् पूर्णं कृतवान्। सर्वेपि करताडनं कुर्वन्तौ वा इति करताडनं कृतवन्तः। तस्य कृते बहुमानमपि दत्तं, पारितोषिकं। ततः परं 3 मासानन्तरम् एकः भारतात् आगतः। सः किं करोति, मया समग्र ऋग्वेदः कण्ठस्थीकृतः अस्ति। ऋग्वेदः कण्ठस्थीकृतः। ओहो एवं वा। तत्र कति सन्ति इत्युक्ते एतावन्ति वाक्यानि सन्ति पूर्णतया। तद् वक्तुमेव कति घण्टाः अपेक्षितम् इत्युक्ते 60 घण्टाः, 60 अवर्स्। इदानीं ऋक्संहिता पारायणम् इति भवति, ऋक्संहिता होमः इति भवति। कति दिनानि भवति, 8 दिनपर्यन्तं प्रतिनित्यं 4 घण्टाः, होराः। ओ बहु सन्तुष्टः अभवत्। अनन्तरम् अपरः आगतः 3 मासानन्तरं, स द्विवेदी। गणयन्तु कति घण्टाः। अनन्तरं त्रिवेदी, अनन्तरं चतुर्वेदी। तदा भारतस्य विषये तेषां भावना अत्यन्त उत्कृष्टा अभवत्। एवञ्च महाभारतस्य विषये तत्र ईलियड् ಹಾಗೂ ओडिस्सी इति ग्रीक् प्रबन्धाः सन्ति। ग्रीक् प्रबन्धः ईलियड् तथा च ओडिस्सी। तेषां पठ्यपुस्तकेषु मुद्रितमासीत् जगतीतले अत्यन्तं सुदीर्घं साहित्यं, महत्त्वपूर्णसाहित्यं ग्रीक् भाषायां विद्यमान ओडिस्से तथा च ईलियड्। सर्वे पठितवन्तः, सर्वे कण्ठस्थीकृतवन्तः, परीक्षासु लिखितवन्तः, सर्वत्र प्रसारं कृतवन्तः। यदा महाभारतस्य इङ्ग्लिश् अनुवादस्तत्र प्राप्तः, पठन्ति वा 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 महामेरुगौरीशिखरमेतत्। ते एकसूत्रं प्रतिपादयन्ति। तदा सूत्रं स्मर्यताम्, ईलियड् प्लस् ओडिस्से इण्टु 8 = 1 महाभारत। अहं पृच्छामि युष्माकं सन्निधौ,
युष्माकं पुत्राः एतद्विषयं जानन्ति वा? पौत्राः पौत्र्यः बान्धवाः ईदृशगर्वास्पदम् अभिमानास्पदं विषयं जानन्ति वा? जानन्तः ते स्वमित्रैः सह वार्तालापं कुर्वन्ति वा? ईदृशविषय लिविङ्ग् वेद दर्शनं यदस्ति चरमलक्ष्यं किं स्यात् इत्युक्ते वेदाः जीवन्ति अस्माकं गृहेषु, अस्माकं जिह्वासु, अस्माकं जीवनस्य प्रसङ्गेषु लिविङ्ग् वेदा भवति इत्येव अयम् उद्देशः इति अहं तर्कयामि. अतः अत्र वदे ನಿದ್ರಾವಸ್ಥೆಯಲ್ಲಿದ್ದ ನಮ್ಮ ಜನರು ಪಾಶ್ಚಾತ್ಯ ಪಂಡಿತರ ಗ್ರಂಥ ಪ್ರಕಾಶನದಿಂದಲೂ ಪರಿಶೋಧನೆಗಳಿಂದಲೂ ಎಚ್ಚೆತ್ತರು. ಜಾಗೃತಿ ಜಗತಃ ಅನ್ಯ ಕೋಣಾದ್ ಅಭವತ್ ಮದನಸ್ತಿ. ಯತೋಹಿ ಸಮಗ್ರ ಜಗತ್ತೇವ ಅಸ್ಮಾಕಂ ಕುಟುಂಬ ವಸುದೈವ ಕುಟುಂಬಕಂ. ಶರ್ಮಣ್ ದೇಶ ಜರ್ಮನ್ ಮ್ಯಾಕ್ಸ್ ಮುಲ್ಲರ್ ಮಹೋದಯನ ಕಿಮುಚ್ಯತೆ ಶರ್ಮಣ್ಯ ದೇಶ ಜಾತೇನ ಸ ವದತಿ ಜರ್ಮನ್ ದೇಶ ಇತಿ ನ ವದತಿ. ಅರೆ अस्माकं देशस्य नाम शर्मण्यदेश, शर्मदेश. शर्म इत्युक्ते सुखं, सुखदायी देशः. आक्स्फर्ड् यूनिवर्सिटि तस्य आसीत्. आक्स्फर्ड् इति समीचीनं नास्ति. गोतीर्थपुरवासिना शर्मण्यदेशजातेन गोतीर्थपुरवासिना स्वस्य नाम म्याक्स् मुल्लर् इति मातापितृभ्यां नाम दत्तं. म्याक्स् मुल्लर् तत्र का संज्ञा अस्ति? आस्ट्रेलिया कः अर्थः अस्ति? अमेरिका AMA RICA तावदेव. अन्तः विभज्य पश्यामः चेत् किमपि विशिष्टं न भवति. परन्तु भारत उच्यते चेत् तथा भवति. अरविन्द इत्युच्यते चेत् तथा रीत्या महान्तः भवति. एवं म्याक्स् मुल्लर् आसीत् किल, मोक्षमुल्लर भट्टेन भाष्यमेतत् प्रकाशितम्. ऋग्वेदः प्रथमवारं जर्मन् देशे म्याक्स् मुल्लर् महाशयेन परिशोधनं कृत्वा प्रकाशितः अयं ग्रन्थः. तद् दृष्ट्वा अस्माकं भारतीयेषु चैतन्यं पुनर्विकसितं. वयं किं कुर्मः? स्थानीयभाषासु वयमपि कुर्मः म्याक्स् मुल्लर् आदर्शः इति. म्याक्स् मुल्लर् विभिन्नचिन्तनमासीत्. आर्यद्रविड तदन्यते. तस्य पूर्वपक्षः कुत्सितसिद्धान्तः. परन्तु वेदविषये तेन 50 इयर्स् संशोधनं कृत्वा प्रकाशनार्थमेव 24 इयर्स् तथा लिखितमस्ति. 24 इयर्स् पर्यन्तं शोधनं कृत्वा मुद्रणं परिष्कार इत्यादिकं कृत्वा तेन भाष्यमेतत् प्रकाशितमिति स्वऋग्वेदस्य प्रकटनस्य पीठिकायाम् अमुं श्लोकं लिखति. अतः वेदा लिविङ्ग् इति अस्माभिः चिन्तनीयमिति अहं प्रार्थयामि. कांश्चित् विषयान् वक्तुकामः आसं, परन्तु अन्ये विषयाः उक्ताः. इदानीम् एवं करोमि. सायनभाष्यವನ್ನು ಅನುಸರಿಸಿದ್ದರೂ इतर प्राचीनभाष्यकाराणां मतानि यानि सन्ति तानि अत्र सङ्गृहीतानि. स्कन्दस्वामी, वेङ्कटमाधव तेषामपि स्वीकृतम्. अत्र एतद् ग्रन्थे व्याख्यानसमये अष्टमुखानि सन्ति. आदौ ऋचः संहितापाठः, अनन्तरं पदपाठः स्थूलाक्षरेषु, अनन्तरं सायनभाष्यम्, अनन्तरं कर्णाटकभाषायां प्रतिपदार्थः, अनन्तरं भावार्थः, अनन्तरं इंग्लिश् अनुवादः, अनन्तरं विशेषविषयः, अनन्तरं व्याकरणविषयः. अष्टमुखीन व्याख्यानम् अत्र विशिष्टमस्ति. तत्र कानि कानि पुस्तकानि तैः अवलोकितानि पण्डितैः इत्युक्ते अत्र 62 ग्रन्थानां नामानि सन्ति. बिब्लियोग्रफी 62 ग्रन्थाः तैः अवलोकिताः. तदनन्तरमेव तैः तत्र लेखितुम् आरब्धाः. तथा च ते नम्रतायां लिखन्ति. ಪ್ರತಿಮಂತ್ರದಲ್ಲೇ ಮೇಲೆ ಹೇಳಿದ 12 ಅಂಶಗಳಿವೆ. ಇಷ್ಟು ವಿಷಯಗಳನ್ನು ಹೇಳಿದ್ದರೂ ವಿಷಯ ವಿಮರ್ಶೆಯು ಸಮಗ್ರವಾಗಿ ಆಯಿತು ಎಂದು ಭಾವಿಸಬಾರದು. ಋಗ್ವೇದಸ್ಯ ಪೂರ್ಣ ವ್ಯಾಖ್ಯಾನಂ ಅಸ್ಮಾಭಿರ್ಲಿಖಿತಮಿತಿ ನ ವಯಂ ಮನ್ಯಾಮಹೇ. ತಥಾ ನಾಸ್ತಿ. ಹೇಳಬೇಕಾದ ವಿಷಯಗಳು ಬೇಕಾದಷ್ಟಿವೆ. ಈಗ ನಾವು ಹೇಳಿರುವುದು ವೇದಾರ್ಥವೆಂಬ ಅಗಾಧವಾದ ಸಮುದ್ರದ ಜಲರಾಶಿಯಲ್ಲಿ ಏಕ ಬಿಂದು ಕೇವಲಂ. ನಮ್ರತಾ ಕಥಂ ಸ್ಯಾತ್? ಯಥಾ ಕಾಳಿದಾಸೇನ ಉಚ್ಯತೆ ಕ್ವಸೂರ್ಯ ಪ್ರಭವೋ ವಂಶಃ ಕ್ವಚ ಅಲ್ಪ ವಿಷಯ ಮತಿ ತಿತೀರ್ಷು ದುಷ್ಟರಾಚ ಉಡುಪೇನಾಸ್ಮಿ ಸಾಗರಂ. ಲಘು ಉಡುಪಂ ಸ್ವೀಕೃತ್ಯ
अहं सागरं लङ्घयामि इति चेत् कथं भवति तथा भवति इति अस्ति. ಸಾವಿರಾರು ವರ್ಷಗಳ ಅವಧಿಯಲ್ಲಿ ಕೋಟ್ಯಂತರ ವಿದ್ವಾಂಸರುಗಳು ಅವರವರ ಸಾಮರ್ಥ್ಯವಿದ್ದಂತೆ ಅನೇಕ ಪ್ರಮಾಣ ಗ್ರಂಥಗಳ ಆಧಾರದಿಂದಲೂ ಪರಿಶೋಧನೆಯಿಂದಲೂ ವೇದಾರ್ಥವನ್ನು ವಿವರಿಸಲು ಪ್ರಯತ್ನಪಟ್ಟರು. ಕೃತಾರ್ಥರಾದೆವು ವಯಂ ಸರ್ವೇ ಸಫಲಾಹ. ತಾವು ಕೈಗೊಂಡ ಕೆಲಸವು ಸಾಂಗವಾಗಿ ನೆರವೇರಿತೆಂದು ಹೇಳಬೇಕಾದ ವಿಷಯವೇ ಇಲ್ಲ ಇದರಲ್ಲಿ ಅಂತ ಹೇಳಲಿಕ್ಕಾಗಲ್ಲ. ಅಸ್ಮಾಕಂ ಕೇವಲಂ ಏಕ ಚಂಚೋ ಪ್ರವೇಶ ತಾವದೇವ ವಿಶಾಲ ಅಗಾಧ ವಿಷಯ ಇತಿ ತಥಾ ಉಚ್ಯತೆ. 62 ಗ್ರಂಥಾः ತैः उक्तं. पाश्चात्यविदिषां ग्रन्थाः अपि अधीताः एतैः. यतोहि विल्सन्, ग्रेफिक्, लुड्विग्, ग्रास्मन्, विण्टर्निट्स्, आर्नाल्ड्, कीत्, मैक्स्मुलर्, पीटर्सन्, पिचल्, रोत्, गेल्नर्, हिल्ब्राड्, वोल्डन्बर्ग्, ರೋಸನ್, ಬ್ಲೂಮ್ಫೀಲ್ಡ್ ಇತ್ಯಾದಿ ಇಂಗ್ಲಿಷ್, ಜರ್ಮನ್ ಭಾಷೆಗಳಲ್ಲಿ ವೇದ ವಿಚಾರವಾದಂತಹ ಗ್ರಂಥಗಳನ್ನು ನಾವು ಓದಿದ್ದೇವೆ. ಓದಿ ಆ ನಂತರ ಕನ್ನಡದಲ್ಲಿ ಇರ್ತಾರೆ ಬೈತೀಯ. ಪಾಶ್ಚಾತ್ಯ ವಿದುಷಾಂ ವೇದ ಸಂಸ್ಕಾರ ನ ಭವತಿ ಸ್ಮ. ವೇದ ವಿಷಯ महती आसक्तिः, महती श्रद्धा. अस्माभिः ज्ञातव्याः एते विषयाः इति तेषां कृते बहु स्फूर्तिः भवति स्म. परन्तु प्राक्तनजन्मनां संस्काराः न भवन्ति स्म. कस्यचित् भवति स्म. आङ्ग्लभाषायाम् एका कविः आसीत्. तस्य नाम बहु प्रसिद्धं नाम तत्. सः संस्कारयुक्तः भूत्वा भारतीयानां दर्शनानां जीवनानां यद्यदासीत् लक्ष्यं तद् लक्ष्यं तत्र सम्यक् कृतमासीत्. तथा रीत्या एकः कविः आसीत्. परन्तु एतेषां सर्वेषां कृते तादृशः संस्कारः नासीत्. केवलं भाषारूपेण ते अनुवादं कुर्वन्ति स्म. वेदस्य किं भवति? आध्यात्मिकार्थः, आदिदैवार्थः, आदिभौतिकार्थः इति त्रयः अर्थाः भवन्ति. इतोपि अधिकाः अपि स्युः. यतोहि वेदो नाम सागरः. तैः केवलम् आदिभौतिकं स्वीकृत्य, यथा वाक्यं स्वीकृत्य कर्तृक्रियापदरूपं स्वीकृत्य कुर्वन्ति स्म. रामकृष्ण ए ग्रेट् गूस् इति एकः अनुवादं कृतवान् आसीत्. परमहंस इत्यस्ति किल. परमहंस नाम ग्रेट् गूस्. तादृश अनुवादः आङ्ग्लानां भवन्ति स्म. अतः एते लिखन्ति अस्माभिः ते च अनुवादाः लक्षिताः दृष्टाः, परन्तु ते सर्वेपि मान्याः न सन्ति. अत्र 36 सम्पुटेषु 30 सम्पुटानि 30 वाल्यूम्स् समग्रऋक्संहितायाः कृते, तथा च 3 सम्पुटानि ऐतरेयब्राह्मणस्य कृते, एकं सम्पुटम् ऐतरेय उपनिषदः कृते, अन्तिमसम्पुटद्वयं निघण्टु तथा च यत् निरुक्ता अस्ति तद्विषयमधिकृत्य इति टोटल् 30,000 प्रिण्टेड् पेजस्. एकैके सम्पुटे एवरेज् 800 एवं भवति. तादृश विशिष्टमत्र प्रवृत्तमिति अस्माभिः ज्ञातव्यम्. अन्ते अहं कांश्चित् विषयान् उक्त्वा प्रश्नोत्तरार्थम् अवकाशं दास्यामि. अन्यभाषासु मराठी, बाङ्ग्ला, हिन्दी इत्यत्र वेदानाम् अनुवादार्थं ऋग्वेदस्य प्रयत्नः कृतः, परन्तु सफलः नाभवत्. द्वित्राणाम् अध्यायानाम् अर्थलेखने एव प्रकाशने एव तत्रैव विरतः अभवत्. ಇಂತಹ ಗ್ರಂಥವಿಲ್ಲದ ಸ್ಥಳೀಯ ಭಾಷೆ ಅಪೂರ್ಣ ಆಗುತ್ತದೆ. ಬೇರೆ ಬೇರೆ ಭಾಷೆಯಲ್ಲಿ ಬರೀಬೇಕು ಅಂತ 47ನೇ ಇಸ್ವಿಲಿ ಅವರು ಬರೆದಿದ್ರು. ಹಾಗೆ ಸರ್ವಜಿತ್ ಸಂವತ್ಸರದ ವಿಜಯಶ್ರೀ ಶಾಖೆಗಳು ವಯಂ ವದಾಮಃ. ಋಗ್ವೇದೆ 21 ಶಾಖಾಃ, ಯಜುರ್ವೇದೆ 800 ಶಾಖಾಃ, सामवेदे 1000 शाखाः इति. परन्तु शाखानां नामानि वयं न जानीमः. कुत्रचित् यजुर्वेदस्य 5 नामानि जानीमः. अत्र पुस्तके ऋग्वेदस्य 21 शाखानामपि नामानि दत्तानि. यजुशाखा शुक्लयजुर्वेद 17, तथा च कृष्णयजुर्वेदस्य 86 नामानि तत्र दत्तानि. एवं सामवेदस्य यद्यपि 1000 न लब्धानि 30 एवं नामानि दत्तानि सन्ति. तथा रीत्या अस्माकं लिविङ्ग् वेदा अस्ति इति अस्माभिः चिन्तनीयः विषयः भवति. तादृशे सन्दर्भे ऋग्वेदस्य अयं विषयः समग्र वेदसाहित्ये एव
अत्यन्तम् उल्लेखार्ह प्रकाशनमिति अहं तु मन्ये इत्युक्त्वा इदानीं प्रश्नावकाशः अस्ति विचारविनिमयार्थम् अहम् अवकाशं दास्यामि नमस्कारः